श्रीमद् रामायणे सुन्दरकाण्डे चतुस्त्रिंशः सर्गः। तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियोतपः दुःखापि भूतायाः सान्त्वमुत्तरमब्रवीत्। अहं रामस्य सन्देशात् देवि दूतस्तवागतः। वैदेही कुशली रामः त्वां च कौशलमब्रवीत्। यो ब्राह्ममस्त्रं वेदां च वेदविदाम्बरः स त्वां दाशरथी रामो देवि कौशलमब्रवीत्। लक्ष्मणश्च महातेजा बर्दुस्तेऽनुचरप्रियः कृतवान् शोकसन्तप्तः शिरसा देवीवादनम्। सा तयोः कुशलं देवी निशम्य नरसिंहयोः प्रीतिसंहृष्ट सर्वाङ्गी हनुमन्तम् अताब्रवीत्। कल्याणी बत गातेयं लौकिकी प्रतिभाति मा एदि जीवन्तमानन्दो नरं वर्षशदातपि। तया समागते तस्मिन् प्रीतिरुत्पादित अद्भुता। परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः। तया समागते तस्मिन् प्रीतिरुत्पदिताद्भुता। परस्परेण चालापं विश्वस्तौ तौ प्रचक्रतुः। तस्यास्तद्वचनं श्रुत्वा हनुमान् हरियोतपः सीताया शोकदीनायाः समीपम् उपचक्रमे। यथा यथा समीपं स हनुमान् उपसत्पति तथा तथा रावणं सा तं सीता परिशङ्गते। अहो दिग्दुष्कृतमिदं कथितं हि यदस्य मे रूपान्तरमुपागम्य स एवायं हि रावणः। ताम् अशोकस्य शाखां सा विमुक्त्वा शोककर्षिता तस्यामेव अनवद्याङ्गी धरण्यां समुपाविशत्। हनुमानपि दुःखार्थां तां दृष्ट्वा भयमोहिताम् अवन्तद महाबाहुः ततस्तां जनकात्मजां। सा चैनं भयवित्रस्ता भूयो नैवाप्युदैक्षत। तं दृष्ट्वा वन्दमानं तु सीता शशिनिभानना अब्रवीदीर्घमुच्चवस्य वानरं मधुरस्वरा। मायां प्रविष्टो मायावी यदि त्वं रावणस्वयम् उत्पादयसि मे भूयः सन्तापं तन्न शोभनं। त्वं परित्यज्य रूपं यः परिव्राजकरूपधृत् जनस्थाने मया दृष्टः त्वं स एवासि रावणः। उपवासकृशां दीनां कामरूपनिशाचर सन्तापयसि मां भूयः सन्तप्तां तन्न शोभनम्। अथवा नैतदेवं हि यन्मया परिशङ्गितं मनसो हि मम प्रीतिः उत्पन्ना तव दर्शनात्। यतिरामस्य दूतस्त्वम् आगतो भद्रमस्तु ते। पृच्छामि त्वां हरिश्रेष्ठ प्रिया राम कथाहि मे गुणान् रामस्य कथय प्रियस्य मम वानर। चित्तं हरसि मे सौम्य नदीकूलं यतारयः। अहो स्वप्नस्य सुखदा यागमेवं चिराकृता। प्रेषितं नाम पश्यामि राघवेन वनौकसं। स्वप्नेऽपि यद्यहं वीरं राघवं सह लक्ष्मणं पश्येयं नावसीदेयं स्वप्नोऽपि मम मत्सरी। नाहं स्वप्नमिमं मन्ये स्वप्ने दृष्ट्वा हि वानरं न शक्योऽप्युदयप्राप्तुं प्राप्तश्चाप्युदयो मम। किं नु स्याचित्तमोहोऽयं
भवेद्वातगतिस्त्वियम् उन्मादजो विकारो वा स्यादियं मृगतृष्णिका अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः सम्बुद्धे चाहमात्मानम् इमं चाभिवनौकसम् इत्येवं बहुधा सीता सम्प्रदार्य बलाबलं रक्षसां कामरूपत्वात् मेनेतं राक्षसाधिपम् एतां बुद्धिं तदा कृत्वा सीता सादनुमध्यमा न प्रतिव्याजहाराथ वानरं जनकात्मजा सीताया चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैः तदा तां सम्प्रहर्षयन् सीताया चिन्तितं बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैः तदा तां सम्प्रहर्षयन् आदित्यैव तेजस्वी लोककान्तर्षशीयता राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणापन्नच्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाक् देवो वाचस्पतिर्यथा रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान् तानक्रोधप्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायाम् अष्टब्धो यस्य लोको महात्मनः अपक्रम्य आश्रमपदान् मृगरूपेण राघवं शून्ये येनापनीतासि तस्य द्रक्ष्यसि तत्फलम् न चिरात्रावणं संख्ये यो वधिष्यति वीर्यवान् क्रोधप्रमुक्तैऋषिभिः ज्वलदद्भिरिव पावकैः तेनाहं प्रेषितो दूतः त्वत्सकाशं मिहागतः पत्वियोगेन दुःखातः स त्वां कौशलमब्रवीत् लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वां कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानां स त्वां कौशलमब्रवीत् नित्यं स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेही राक्षसी वशमागता न चिराद्रक्षसे रामं लक्ष्मणं च महाबलं मध्ये वानरकोटीनां सुग्रीवं चामितौजसम् अहं सुग्रीवसचिवो हनुमान् नाम वानरः प्रविष्टो नगरीं लङ्कां लङ्घयित्वा महोदधिं कृत्वा मूर्ध्नि पदन्यासं रावणस्य दुरात्मनः त्वां द्रष्टुमुपयातोऽहं समाश्रित्य पराक्रमं नाहमस्मि तदा देवी यथा मामवगच्छसि विशङ्का त्यज्यतामेषा श्रद्धस्त्व वदतो मम इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 34 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।